श्री तुलसी स्तोत्रम्। तुलसी श्री सखी शुभे पापहारिणी पुण्यदे। नमस्ते नारदनुते नारायण मनः प्रिये। मनः प्रसाद जननी सुख सौभाग्यदायिनी। आधि व्याधि हरे देवी तुलसी त्वां नमाम्यहम्। यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता। यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम्। अमृतां सर्वकल्याणीं शोकसन्तापनाशिनीं। आदिव्याधि हरिं नृणां तुलसी त्वां नम्राम्यहम्। देवैस्त्वां निर्मिता पूर्वम् अर्चितासि मुनीश्वरैः। नमो नमस्ते तुलसी पापं हर हर प्रिये। सौभाग्यं सन्ततिं देवी धनं धान्यं च सर्वदा। आरोग्यं शोकशमनं कुरु मे माधव प्रिये। तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा। कीर्तितापि स्मृता वापि पवित्रयति मानवम्। या दृष्टा निखिलागसङ्गसमने स्पृष्टा वपुः पावने। रोगाणामभिवन्दिता निरसने सिक्तानन्तकत्रासिने। प्रत्यासत्ते विधायिने भगवतः कृष्णस्य संरोपिता। न्यस्ता तच्छरणे विमुक्तफलदा तस्यै तुलस्यै नमः। श्री शालिग्राम स्तोत्रम्। युधिष्ठिर्वाच श्रीदेव देव देवेश देवतार्चनमुत्तमम्। तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे। 10 योजन विस्तीर्णा महाक्षेत्र वसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति। शालग्रामशिलावारे पापहारे नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधि विनाशनं। विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अंगलग्नं मनुष्याणं ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम्। प्रक्षाल्यशुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च। सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु। योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायतकोटिपुण्यं। खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। शालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना। न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवायकसम्भवम्। शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितम्। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते। सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते।
श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदा कूर्मा शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरिषु काञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्द्रष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटि सहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात् तुलसी श्री सखी शुभे पापहारिणी पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये मनः प्रसाद जननी सुख सौभाग्यदायिनी आधे व्याधे हरे देवी तुलसी त्वां नमाम्यहम् यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम् अमृतां सर्वकल्याणीं शोकसन्तापनाशिनीं आधे व्याधे हरिं नृणां तुलसी त्वां नम्राम्यहम् देवैस्त्वां निर्मिता पूर्वम् अर्चितासि मुनीश्वरैः नमो नमस्ते तुलसी पापं हर हर प्रिये सौभाग्यं सन्ततिं देवी धनं धान्यं च सर्वदा आरोग्यं शोकशमनं कुरु मे माधव प्रिये तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् या दृष्टा निखिलाघसङ्गशमने स्पृष्टा वपुः पावने रोगाणामभिवन्दिता निरसने सिक्तानन्तकत्रासिने प्रत्यासत्ते विधायिने भगवतः कृष्णस्य संरोपिता न्यस्ता तच्छरणे विमुक्तफलदा तस्यै तुलस्यै नमः। श्री शालिग्राम स्तोत्रम्। युधिष्ठिर्वाच श्रीदेव देव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत्
उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारे पापहारे नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणं ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम् प्रक्षाल्यशुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवायकसम्भवम् शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदा कूर्मा शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिबडे च महादुःखं शूलाग्रे तुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरिषु काञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्द्रष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः
ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम्। तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। तुलसी श्री सखी शुभे पापहारिणी पुण्यदे। नमस्ते नारदनुते नारायण मनः प्रिये। मनः प्रसाद जननी सुख सौभाग्यदायिनी। आधि व्याधि हरे देवी तुलसी त्वां नमाम्यहम्। यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता। यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम्। अमृतां सर्वकल्याणीं शोकसन्तापनाशिनीम्। आधि व्याधि हरिं नृणां तुलसी त्वां नम्राम्यहम्। देवैस्त्वां निर्मिता पूर्वम् अर्चितासि मुनीश्वरैः। नमो नमस्ते तुलसी पापं हर हर प्रिये। सौभाग्यं सन्ततिं देवी धनं धान्यं च सर्वदा। आरोग्यं शोकशमनं कुरु मे माधव प्रिये। तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा। कीर्तितापि स्मृता वापि पवित्रयति मानवम्। या दृष्टा निखिलागसङ्गसमने स्पृष्टा वपुः पावने। रोगाणामभिवन्दिता निरसने सिक्तानन्तकत्रासिने। प्रत्यासत्ते विधायिनी भगवतः कृष्णस्य संरोपिता। नस्ता तच्छरणे विमुक्तफलदा तस्यै तुलस्यै नमः। श्री शालिग्राम स्तोत्रम्। युधिष्ठिर्वाच श्रीदेव देव देवेश देवतार्चनमुत्तमम्। तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति। शालग्रामशिलावारे पापहारे नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधि विनाशनम्। विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अंगलग्नं मनुष्याणं ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम्। प्रक्षाल्यशुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायतकोटिपुण्यम्। खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। शालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना। न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवायकसम्भवम्। शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते।
सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरविचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदा कूर्मा शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलम् लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्द्रष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटि सहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात् तुलसी श्री सखी शुभे पापहारिणी पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये मनः प्रसाद जननी सुख सौभाग्यदायिनी आधि व्याधि हरे देवी तुलसी त्वां नमाम्यहम् यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम् अमृतां सर्वकल्याणीं शोकसन्तापनाशिनीं आदिव्याधि हरिं नृणां तुलसी त्वां नम्राम्यहम् देवैस्त्वां निर्मिता पूर्वम् अर्चितासि मुनीश्वरैः नमो नमस्ते तुलसी पापं हर हर प्रिये सौभाग्यं सन्ततिं देवी धनं धान्यं च सर्वदा आरोग्यं शोकशमनं कुरु मे माधव प्रिये तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् या दृष्टा निखिलागसङ्गसमने स्पृष्टा वपुः पावने रोगाणामभिवन्दिता निरसने सिक्तानन्तकत्रासिने प्रत्यासत्ते विधायिने भगवतः कृष्णस्य संरोपिता न्यस्ता तच्छरणे विमुक्तफलदा तस्यै तुलस्यै नमः। श्री शालिग्राम स्तोत्रम् युधिष्ठिर्वाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे
10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारे पापहारे नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणं ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम् प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवायकसम्भवम् शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरविचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदा कूर्मा शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि शुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलम् लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्द्रष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथग् वर्णस्सु दृश्यते
ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम् तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात् तुलसी श्री सखी शुभे पापहारिणी पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये मनः प्रसाद जननी सुख सौभाग्यदायिनी आधि व्याधि हरे देवी तुलसी त्वां नमाम्यहम् यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम् अमृतां सर्वकल्याणीं शोकसन्तापनाशिनीम् आदिव्याधि हरिं नृणां तुलसी त्वां नम्राम्यहम् देवैस्त्वां निर्मिता पूर्वम् अर्चितासि मुनीश्वरैः नमो नमस्ते तुलसी पापं हर हर प्रिये सौभाग्यं सन्ततिं देवी धनं धान्यं च सर्वदा आरोग्यं शोकशमनं कुरु मे माधव प्रिये तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् या दृष्टा निखिलाघसङ्गशमने स्पृष्टा वपुः पावने रोगाणामभिवन्दिता निरसने सिक्तानन्तकत्रासिने प्रत्यासत्ते विधायिने भगवतः कृष्णस्य संरोपिता न्यस्ता तच्छरणे विमुक्तफलदा तस्यै तुलस्यै नमः। श्री शालिग्राम स्तोत्रम् युधिष्ठिर्वाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः शालग्रामशिला यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारे पापहारे नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणं ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम् प्रक्षाल्यशुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्निदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारस्य शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवायकसम्भवम् शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्
कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदा कूर्मा शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिबडे च महादुःखं शूलाग्रे तुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरिषु काञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्द्रष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटि सहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात् तुलसी श्री सखी शुभे पापहारिणी पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये मनः प्रसाद जननी सुख सौभाग्यदायिनी आधि व्याधि हरे देवी तुलसी त्वां नमाम्यहम् यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम् अमृतां सर्वकल्याणीं शोकसन्तापनाशिनीं आदिव्याधि हरिं नृणां तुलसी त्वां नम्राम्यहम् देवैस्त्वां निर्मिता पूर्वम् अर्चितासि मुनीश्वरैः नमो नमस्ते तुलसी पापं हर हर प्रिये सौभाग्यं सन्ततिं देवी धनं धान्यं च सर्वदा आरोग्यं शोकशमनं कुरु मे माधव प्रिये तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयति मानवम् या दृष्टा निखिलाघसङ्गशमने स्पृष्टा वपुः पावने रोगाणामभिवन्दिता निरसने सिक्तानन्तकत्रासिने प्रत्यासत्ते विधायिने भगवतः कृष्णस्य संरोपिता न्यस्ता तच्छरणे विमुक्तफलदा तस्यै तुलस्यै नमः। श्री शालिग्राम स्तोत्रम्। युधिष्ठिर्वाच श्रीदेव देव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच
गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारे पापहारे नमोस्तुते अकाल मृत्युहरणं सर्वव्याधि विनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम् शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अंगलग्नं मनुष्याणं ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम् प्रक्षाल्यशुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारे प्राप्नोति यज्ञायतकोटिपुण्यं खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च सालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवायकसम्भवम् शीघ्रं नश्यन्ति तत्सर्वं सालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम् कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं शङ्खचक्रगदा कूर्मा शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरलं ध्रुवं ललाटे शेषभोगस्तु शिरोपरिषु काञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च लग्नचक्रे भवेद्यादिर्विदारे मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णुर्द्रष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति
दशावतारो देवानां पृथग् वर्णः सुदृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः। ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम्। तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात्। तुलसी श्री सखी शुभे पापहारिणी पुण्यदे। नमस्ते नारदनुते नारायण मनः प्रिये। मनः प्रसाद जननी सुख सौभाग्यदायिनी। आधि व्याधि हरे देवी तुलसी त्वां नमाम्यहम्। यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता। यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम्। अमृतां सर्वकल्याणीं शोकसन्तापनाशिनीम्। आदिव्याधि हरिं नृणां तुलसी त्वां नम्राम्यहम्। देवैस्त्वां निर्मिता पूर्वम् अर्चितासि मुनीश्वरैः। नमो नमस्ते तुलसी पापं हर हर प्रिये। सौभाग्यं सन्ततिं देवी धनं धान्यं च सर्वदा। आरोग्यं शोकशमनं कुरु मे माधव प्रिये। तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा। कीर्तितापि स्मृता वापि पवित्रयति मानवम्। या दृष्टा निखिलागसङ्गसमने स्पृष्टा वपुः पावने। रोगाणामभिवन्दिता निरसने सिक्तानन्तकत्रासिने। प्रत्यासत्ते विधायिनी भगवतः कृष्णस्य संरोपिता। न्यस्ता तच्छरणे विमुक्तफलदा तस्यै तुलस्यै नमः। श्री शालिग्राम स्तोत्रम्। युधिष्ठिरुवाच श्रीदेव देव देवेश देवतार्चनमुत्तमम्। तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति। शालग्रामशिलावारे पापहारे नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधि विनाशनम्। विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अंगलग्नं मनुष्याणं ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबे नित्यं चक्राङ्कितशिलोद्भवम्। प्रक्षाल्यशुद्धं तत्तोयं ब्रह्महत्यां व्यपोहते। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णु योष्णाति नित्यं पुरतो मुरारे। प्राप्नोति यज्ञायतकोटिपुण्यम्। खण्डिता स्फुटिता भिन्ना वह्नि दग्धास्तथैव च। शालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना। न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवायकसम्भवम्। शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितम्। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा।
तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते। श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरभिचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहम् नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितम्। शङ्खचक्रगदा कूर्मा शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणम्। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितम्। पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपटे च महादुःखं शूलाग्रे तुरलं ध्रुवम्। ललाटे शेषभोगस्तु शिरोपरिषु काञ्चनम्। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणम्। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलम्। लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते। लम्बोष्टे च दरिद्रं स्यात् पिङ्गले हानिरेव च। लग्नचक्रे भवेद्यादिर्विदारे मरणं ध्रुवम्। पादोदकं च निर्माल्यं मस्तके धारयेत् सदा। विष्णुर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। सालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा। सालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमा स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथक् वर्णस्सु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्यानां गम्यागम्यकोटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनम् तस्मादष्टगुणं पापं भूमो बिन्दुनिपातनात्।